प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्या। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनान् परित्यजन्ति। प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्या। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनान् परित्यजन्ति। प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्या। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनान् परित्यजन्ति। प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्या। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनान् परित्यजन्ति। प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्या। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनान् परित्यजन्ति। प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्या। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनान् परित्यजन्ति। प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्या। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनान् परित्यजन्ति। प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्या। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनान् परित्यजन्ति। प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्या। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनान् परित्यजन्ति। प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्या। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनान् परित्यजन्ति। प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्या। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धम् उत्तमजनान् परित्यजन्ति।